ऊर्जा साक्षरता प्रशिक्षणस्य 8म मॉड्यूल इत्यत्र भवद्भ्यः स्वागतम्। तथा च एकभाज्यत्रीणि भागम् ऊर्जायाः उपयोगं वर्जयतु इति शीर्षकम् अस्ति। पूर्वतन मॉड्यूल मध्ये वयं ज्ञातवन्तः यत् अस्माभिः सौरशक्तेः उपयोगः समीचीनपद्धत्या कर्तव्यः, अन्यथा भवान् समस्यां सृजति। 20 वर्षाणां रेखायाः अधः 30 वर्षाणां रेखायाः अधः सौर मॉड्यूल इत्यस्य विसर्जनस्य विषये पर्यावरणक्षतिः च यत् सृजति, अतः अस्माभिः सम्यक् उपायः प्रयोक्तव्यः। तस्य सम्यक् उपायस्य प्रथमं सोपानम् ऊर्जायाः उपयोगम् एकभाज्यत्रीणि भागं वर्जनं भवति। किमर्थं तद्वदामि, एताम् अवधारणां स्थापयामः। किमर्थं वदामि यत् अस्माभिः एकभाज्यत्रीणि यावत् ऊर्जायाः उपयोगः वर्जयितव्यः इति। गान्धी महोदयः अवदत् यत् पृथिवी सर्वेषाम् आवश्यकतानां कृते पर्याप्तः, परन्तु कस्यचित् लोभस्य कृते न। अतः यदा वयं चिन्तयामः तदा सः किमर्थम् एवम् अवदत्, किमर्थं सः च शतवर्षपूर्वं तत् अवदत्, किमर्थम् एवम् उक्तवान्। पृथिवी सर्वेषाम् आवश्यकतानां कृते पर्याप्ता अस्ति, किन्तु कस्यचित् लोभस्य कृते न। यदा च भवन्तः तत् वचनं सम्यक् पश्यन्ति, सः तत् किमर्थम् उक्तवान् इति एकं सरलं कारणं यत् ग्रहस्य परिमाणं तस्य सर्वाणि संसाधनानि च सीमितानि सन्ति किल। अस्माकं ग्रहः विश्वे लम्बमानः अस्ति। वयं न शक्नुमः अन्यस्मात् ग्रहात् संवादं कर्तुं, सामग्रीं च आनेतुं च। अतः ग्रहस्य सर्वाणि संसाधनानि नित्यानि सन्ति। पृथिवी मातुः परिमाणं नित्यम् एव भवति। वयं पृथिवीं तानयित्वा बृहत्तरं कर्तुं न शक्नुमः किल। वयं गृहे जलस्य परिमाणं वर्धयितुं न शक्नुमः, वायोः मृत्तिकायाः च परिमाणं वर्धयितुं न शक्नुमः। सर्वं परिमितम् अस्ति। यदा सर्वं परिमितं नियतं च भवति, तदा अस्माकम् उपभोगः अपि परिमितं नियतं च भवेत्, न वा? किं वयं स्वस्य उपभोगं सीमितं कुर्मः? न वा? वस्तुतः विश्वस्य प्रत्येकः देशः किं कर्तुं प्रयतते इति पश्यन्तु। प्रत्येकः देशः स्वस्य उत्पादनं वर्धयितुं, युगं वर्धयितुं, GDP वर्धयितुं च प्रयतते। तथा च उत्पादनं GDP च वर्धयितुं वयं किं कुर्मः? वयं पृथिवीगृहात् संसाधनं गृह्णीमः, न वा? वयं पृथिव्याः धातुं गृह्णीमः, जलं स्वीकुर्मः, परन्तु सर्वाणि संसाधनानि परिमितानि सन्ति। कथं सम्भवति यत् वयम् अधिकाधिकं वर्धयितुं शक्नुमः? कथं सम्भवति यत् वयं सर्वदा उत्पादनम्, उपभोगं च GDP च वर्धयितुं शक्नुमः? सम्भवति वा? चिन्तयतु। न अतीव सरलम् अवगन्तुं न सम्भवति। अतः एकः महत्त्वपूर्णः नियमः यस्य अनुसरणम् अस्माभिः कर्तव्यं च सः अस्ति यत् अस्माकं सर्वेषां संसाधनानाम् उपभोगः सीमितः कर्तव्यः भवेत्। तत् जलं वा, वस्त्रं वा, खनिजं वा, यन्त्राणि वा, सर्वम् अस्माभिः अस्माकम् उपभोगः सीमितः कर्तव्यः। तत् मानवस्य अस्तित्वस्य कृते अतीव महत्त्वपूर्णं, मौलिकं च अस्ति। अतः अस्माकम् उपभोगस्य सीमां निर्धारयितुं प्रथमः नियमः अस्ति संसाधनानाम् उपयोगं वर्जयतु। अस्मिन् सन्दर्भे वयं विद्युच्छक्तेः चिन्तां कुर्मः, ऊर्जायाः चिन्तां कुर्मः। अतः प्रथमं विद्युच्छक्तेः उपयोगः वर्जयितव्यः। अतः वर्जनमित्यस्य किमर्थः? केषाञ्चन संसाधनानाम् अथवा केषाञ्चन उपकरणानाम् उपयोगं त्यक्तुं वा, उपयोगस्य अवधिं न्यूनीकर्तुं वा साधनानि वर्जनं। विरमतु। सत्यं, तदेव अहं वदामि। केषाञ्चन उपकरणानां वा संसाधनानां वा उपयोगं त्यक्तुम् अथवा न्यूनातिन्यूनं तस्य उपयोगं कर्तुं वा पूर्णतया न्यूनीकर्तुं। वर्जनम् इत्यस्य अर्थः किमित्यस्य अर्थः इति। अतः कश्चन वक्तुं शक्नोति यत् वयं सौरशक्तिं प्रयुञ्ज्महे, सौरशक्तिः प्रचुरा अस्ति, वयं यथाशक्ति उपयोक्तुं शक्नुमः किल। परन्तु न। यदि वयं सौरशक्त्याः विषयं चिन्तयामः, अपि च सौरशक्त्या अस्माकं सर्वाः ऊर्जा आवश्यकताः पूरयामः, तथापि सम्भवति चेत् सौर ऊर्जायाः अपि उपयोगः वर्जयितव्यः। इदम् अतीव महत्त्वपूर्णम्। आम्, भवद्भ्यः इदम् आश्चर्यजनकं ध्वनितुं शक्यते, परन्तु अहं भवद्भ्यः तर्कं वक्ष्यामि। प्रथमनियमरूपेण यथाशक्ति सौरशक्तिप्रयोगं वर्जयन्तु इति किमर्थं सम्भवति?
किमर्थं यतः जगति एतादृशः कोऽपि नियमः नास्ति येन पर्यावरणे तस्य प्रभावः न भवति। अस्मिन् जगति यत् किमपि निर्मितं तत्सर्वं किञ्चित् प्रभावं करिष्यति। भवद्भ्यः ऊर्जायाः उपयोगः आवश्यकः, तस्य उत्पादनस्य आवश्यकता भविष्यति। तदर्थं भवता किमपि उपयोगः करणीयः। उपोत्पादाः भविष्यन्ति, प्रदूषकाः भविष्यन्ति, तत्र मुक्तचक्रस्य आवश्यकता भविष्यति। यदा भवान् किमपि निर्माति तदा बहुविधं भवति, अतः पर्यावरणस्य उपरि प्रभावः सर्वदा एव भविष्यति। यद्यपि भवान् सौर ऊर्जा प्रौद्योगिकीनाम् अथवा नवीकरणीय ऊर्जा प्रौद्योगिकीनाम् उपयोगं करोति, आशासे यत् भवद्भ्यः स्पष्टं भवति यत् नवीकरणीय ऊर्जायाः अथवा सौर ऊर्जायाः उपयोगात् अपि किञ्चित् प्रभावः भविष्यति। सौरविद्युत् इत्यस्य उदाहरणं स्वीकुर्मः। भवन्तः जानन्ति सौरपटलेन सौरविद्युत् उत्पादनं कर्तुं शक्यते किल, परन्तु सौरपटलान् विहाय अन्ये बहवः घटकाः सन्ति। संरचनानाम् आवश्यकता अस्ति, तन्त्रयः, बैटरी आवश्यकाः, इलेक्ट्रानिक्स् इत्येतेषाम् आवश्यकता अस्ति, बहूनां वस्तूनाम् आवश्यकता भविष्यति। एतेभ्यः किञ्चित् पर्यावरणीयः प्रभावः भविष्यति। अंगारविद्युत् इत्यनेन सह तुलना क्रियते चेत् पर्यावरणीय प्रभावः बहु लघु भवितुम् अर्हति। अंगारविद्युत् इत्यस्य दृष्ट्या सौरविद्युत् इत्यस्य पर्यावरणीय प्रभावः बहु लघुः भवितुम् अर्हति, परन्तु सः शून्यं न भविष्यति। सम्यक् वा? अतः यदि सौरशक्तिप्रयोगस्य वर्जनं सम्भवति तर्हि अस्माभिः तत् कर्तव्यम्। साधु सौरविद्युत् उत्पादनार्थम् अस्माकं कानि वस्तूनि आवश्यकानि सन्ति? अस्माकं कृते बहूनि वस्तूनि आवश्यकानि। अहञ्च शीघ्रमेव भवन्तं दर्शयिष्यामि यत् अस्माभिः सौरपटलानाम् उपयोगेन विद्युत् उत्पादनात् पूर्वं कानि वस्तूनि निर्मितानि भवन्ति इति। सत्यं, सर्वप्रथमम् अस्माकं सिलिकान् आवश्यकम्। अधिकांशः सौरमॉड्यूल्स् सिलिकान् इत्यस्य उपयोगेन निर्मितानि भवन्ति, तथा च सिलिकान् शुद्ध्यर्थम् अस्माकं बहु ऊर्जायाः आवश्यकता भवति। ततः सिलिकान् 1800 डिग्री सेण्टिग्रेड् तः 2000 डिग्री सेण्टिग्रेड् पर्यन्तं द्विवारं त्रिवारं द्रावणम् आवश्यकं। तत् बहु ऊर्जां गृह्णाति। ततः अस्माभिः सिलिकान् वेफर् इत्यस्य उत्पादनं करणीयं। तदर्थमपि ऊर्जायाः आवश्यकता भवति। सिलिकान् वेफर् इत्यस्मात् सौरभित्तिकाः निर्मातव्याः, तदर्थमपि ऊर्जा आवश्यकी भवति। बहवः प्रदूषकवायवः उपयुज्यन्ते। सौरमॉड्यूल् निर्माणार्थं भवद्भ्यः काचस्य, अल्यूमिनियं चतुष्कोणस्य तथा च भवद्भ्यः तत्सम्पुटीकरणस्य आवश्यकता वर्तते। तत्सर्वं किञ्चित् पर्यावरणीयप्रभावं जनयिष्यति। ते किञ्चित् ऊर्जां प्रयोक्ष्यन्ति, तथा तैः किञ्चित् पर्यावरणीयप्रभावः भविष्यति। परन्तु न केवलम् एतत् वस्तु, न केवलं सौरपटलः, सिलिकान् सौरकोशः, अपि तु अस्माकं बैटरी अपि आवश्यकम्। बैटरी निर्माणार्थं भवद्भ्यः ऊर्जायाः आवश्यकता भवति। बैटरी इत्येतेषु रसायनानि सन्ति, तथा च यदा एतेषां बैटरी इत्येतेषां निष्कासनं भवति तदा ते किञ्चित् प्रदूषणम् उत्सर्जयन्ति, अतः अधिका ऊर्जा आवश्यकी भवति। इन्वर्टर् इत्यस्मै केचन इलेक्ट्रानिक्स् आवश्यकाः, येन सौरपटलात् डीसी विद्युत्तः एसी विद्युत् रूपेण परिवर्त्यते। तैः केचन दुष्प्रभावाः भविष्यन्ति। सौरपटलान् मौण्ट् कर्तुम् अस्माकं काचित् संरचना अपि आवश्यकी। अस्माकं कृते केचन केबल् आवश्यकता अपि भविष्यति, यत् एकस्मात् छादतलात् कक्षां प्रति प्रसारणं कर्तुं साहाय्यमाचरति। अहं वक्तुं प्रयतमानोऽस्मि यत् एतेषु प्रत्येकं घटकं निर्मातव्यं, यस्मिन् केचन प्रदूषकाः भविष्यन्ति, तथा च तेषां निष्कासनं जीवनस्य समाप्तेः अनन्तरं करणीयं, भवतु 20 वर्षाणि 30 वर्षाणि वा। अतः अस्माभिः एतेषां सर्वेषां वस्तूनाम् उपयोगः यथाशक्ति परिहर्तव्यः। यदि वर्जयितव्यम् अस्ति, भ्रमः मा भवतु, तथापि सौरपटलस्य बैटरी संरचिततारस्य च उपयोगेन कार्बन् उत्सर्जनं, प्रदूषणं च अंगार आधारित विद्युत् उपयोगात् बहु न्यूनं भवति। अपि च पेट्रोल् डीजल् उपयोगं कुर्वन्ति, तस्मादपि बहु न्यूनम् अस्ति। आम्, परन्तु शून्यं नास्ति, स्मरन्तु इदम्। अतः अस्माभिः सौरशक्तिः प्रयोक्तव्या, परन्तु यदि वर्जनं सम्भवति तर्हि सौरशक्तेः उपयोगं वर्जयन्तु। तदेव भावम् आनेतुम् इच्छामि। प्रथमं वाक्यं यत् गान्धी दर्शनस्य अनुसरणं करोति, यत् सर्वेषाम् आवश्यकतायाः कृते पर्याप्तम् अस्ति, परन्तु कस्यचित् लोभस्य कृते न। अतः अग्रिमः प्रश्नः अस्ति यत् किं वर्जयितुं शक्यते। मह्यं सर्वम् आवश्यकं यदहम् उपयुनज्मि। मह्यम् एसी, रेफ्रिजरेटर्, शीतलकं, मार्जनयन्त्रम्, एतत् आवश्यकं तत् आवश्यकं। किं वर्जयितुं शक्यते? अन्ये ये परिहर्तुं शक्यन्ते। आम्, अनेकानि वस्तूनि सन्ति। यदा अहं वायुमण्डलपरिवर्तनस्य अपायानां विषयं, विनाशकारित्वस्य विषयम् अवगतवान् अभवम्, तदा अहं स्वयमेव द्रष्टुम् आरब्धवान् किं परिहर्तुं शक्यते। साधु बहवः विषयाः सन्ति ये मया वर्जिताः। अहं गृहे वातानुकूलकस्य उपयोगं न करोमि।
शीतलकं सूक्ष्मतरङ्गयन्त्रं जलोष्णकारकं च नास्ति। वयं सुखिनः स्मः, मम परिवारः च सुखी अस्ति, न तु वयं धनिनः न स्मः एतत् सर्वं क्रेतुं न शक्नुमः इति। एतानि सर्वाणि वस्तूनि वयं क्रेतुं समर्थाः स्मः, परन्तु केवलं यतोहि तानि सर्वाणि वस्तूनि उपयुज्य पर्यावरणीयप्रभावः भविष्यति, यस्य मूल्यं मम बालकाः दास्यन्ति, अतः एकः उत्तरदायी पिता भूत्वा मया स्वस्य उपभोगः सीमितः कर्तव्यः। साधु किं परिहर्तुं शक्यते? प्रथमः क्रमाङ्कः, अहं मन्ये यत् वातानुकूलकस्य उपयोगः वर्जयितुं शक्यते। अहं भवद्भ्यः यत् तर्कं दास्यामि तदर्थं भवन्तः स्वयमेव अवगमिष्यन्ति यत् अस्माभिः वातानुकूलस्य प्रयोगः किमर्थं वर्जयितव्यः इति। यदि भवान् एकघण्टां यावत् वातानुकूलकस्य उपयोगं करोति, सामान्यं सार्ध टन् वातानुकूलकं प्रायः एकघण्टां यावत् उपयुङ्क्ते, तर्हि तस्य 1 यूनिट् विद्युत् आवश्यकं भवति। 1 यूनिट् वयं च पूर्वस्मिन् मॉड्यूल् मध्ये दृष्टवन्तः यत् एकस्य विद्युत् घटकस्य परिणामः 1 किलोग्राम् अङ्गाराम्लवायुः प्रायः 1 किलोग्राम् अङ्गाराम्लवायुः उत्सर्जितः भवति। 1 यूनिट् 1 किलोग्राम् अङ्गाराम्लवायुः अस्ति, यतः 80तः 85% वा प्रायः 80% ऊर्जा अङ्गारात् आगच्छति। अतः च 1 किलोग्राम् अङ्गाराम्लवायुः यदा वायुमण्डले उत्सर्जितः भवति तदा तस्य किञ्चित् भागः अल्पकाले एव संविलीनं भवति, परन्तु अधिकांशः प्रायः 200-400 वा दीर्घवर्षपर्यन्तं वायुमण्डले एव तिष्ठति। अयम् अङ्गाराम्लवायुः वायुमण्डले एव तिष्ठति, तथा अङ्गाराम्लवायोः कार्यं किम्? वैश्विकतापनम्। अतः 200-400 वर्षाणि यावत् वैश्विकतापनं करिष्यति। अतः सारांशेन 1 घण्टायाः आरामः, 1 घण्टायाः वातानुकूलकस्य उपयोगः, 1 घण्टायाः आरामः। अस्माकम् 1 घण्टायाः आरामः 200-400 वर्षपर्यन्तं दुःखसिका भवति। कः च एताम् असुविधां वहति? अहं मन्ये ये जनाः एसी इत्यस्य उपयोगं कुर्वन्ति ते सर्वे 40, 50, 60, 70 वर्षाणाम् अनन्तरं म्रियन्ते। अतः 200-400 वर्षपर्यन्तम् असुविधां कः सहते? तेषां बालकाः, तेषां बालकाः च तेषां बालकाः, वंशजाः च भवन्तः इदानीं यत् कुर्वन्ति तस्य फलम् अनुभवन्ति। यदि भवान् अस्मात् दृष्ट्या पश्यति तर्हि अद्यत्वे वातानुकूलकस्य उपयोगः वस्तुतः अपराधः न वा? विशेषतः यदा अङ्गार आधारित विद्युत् माध्यमेन चालितं भवति तत् वस्तुतः दुष्टं। चिन्तयतु, अहं मन्ये यतोहि अस्माकं वंशजाः, अस्माकं स्वसन्ततिः भवतः आरामस्य मूल्यं दातुं गच्छन्ति यत् भवन्तः सम्प्रति आनन्दं लभन्ते। साधु वयं चिरकालं यावत् वातानुकूलन यन्त्रं विना जीवामः न वा? भवन्तः जानन्ति वर्षसहस्राणि वयं जीविताः, अतः वातानुकूलानाम् आवश्यकता नास्ति। वस्तुतः स्वास्थ्याय इदं हितकरं नास्ति, यतोहि यदि भवान् वातानुकूलितक्षेत्रस्य च अन्तः बहिः च गच्छति तर्हि तस्य प्रभावः भवतः शरीरे भविष्यति। साधु किमन्यत् परिहर्तुं शक्यते? जलोष्णकारकयन्त्रम्। यदा वयं विद्युत् उपयुञ्ज्महे यत् जलस्य तापनार्थं जालतः आगच्छति तत् अत्यन्तं दुष्टं। यत् केवलम् एकं स्नानं, यदा कदापि भवन्तः उत्तमेन उष्णस्नानजलेन स्नानं कुर्वन्ति, केवलम् एकेन स्नानेन भवन्तः प्रायः 1 यूनिट् इत्यस्य आवश्यकताम् अनुभवन्ति। भवन्तः जानन्ति सामान्यतया 2-3 किलोवाट् गीजर् यत् वयम् उपयुञ्ज्महे, 20-30 निमेषान् यावत् तस्य उपयोगं कुर्वन्तु, तत् 1 विद्युत् यूनिट् 1 स्नानाय उपभोगं करिष्यति। किं भवता उष्णजलेन न स्नातव्यमिति भावः? न, शिशिरसमये भवता कर्तव्यं, परन्तु ग्रिड् आधारित विद्युत् प्रयोगस्य अपेक्षया भवन्तः LPG आधारस्य उपयोगं कुर्वन्तु। तत् बहु अधिकं कार्यक्षमम् अस्ति, तथा च तत् तत्क्षणिकं नोद्यगण्डव्यवस्था नास्ति किल? यदा भवन्तः स्वस्य जलोष्णकारके गण्डं नोदन्ति तदा भवन्तः दुरुपयोगं वा अतिप्रयोगं वा कुर्वन्ति। यदा भवन्तः LPG उपयुञ्जन्ति तदा भवन्तः सीमिताः भविष्यन्ति। अतः एव महत्त्वपूर्णं, परन्तु एकं स्नानं 1 विद्युत् घटकस्य तुल्यम् अस्ति, तथा च एकः विद्युत् घटकः 1 किलोग्राम् अङ्गाराम्लवायोः उत्सर्जनस्य समं भवति। तथा च 1 किलोग्राम् अङ्गाराम्लवायुः वायुमण्डलपरिवर्तने 200-400 वर्षाणां योगदानं करोति। अहं व्यक्तिगतरूपेण मन्ये यत् वास्तविकरूपेण दुष्टं कार्यम् अस्ति, तत् प्रायः अपराधित्वम् अस्ति। विशेषतः यदा भवन्तः 1 घण्टायाः आरामस्य वा एकस्य उष्णजलस्य स्नानस्य वा फलं न खादन्ति, भवतः बालकाः तस्य मूल्यं दास्यन्ति, भवतः पौत्राः एव तस्य मूल्यं दास्यन्ति। अतः शीतलकस्य उपयोगः परिहर्तव्यः।
अतः सम्भवे सति वातानुकूलानाम् उपयोगः परिहर्तव्यः। किमन्यत् अन्यानां बहूनां वस्तूनां परिहरणं शक्यं, यथा शीतलकस्य उपयोगं त्यक्तुं शक्यते। अहं भवद्भ्यः तत् उदाहरणं ददामि यत् भवन्तः जानन्ति यत् क्षीरं भारते भवन्तः जानन्ति कृष्णस्य कथाभ्यः आरभ्य उत्पद्यते। तत्र शीतलकः नासीत्, तथा च शताब्दानि यावत् भारतीय अर्थव्यवस्था दुग्धस्य उपयोगं कुर्वन्ती अस्ति। अद्यापि च ग्रामाः सन्ति यत्र ते शीतलकस्य उपयोगं न कुर्वन्ति। किं तेषां दुग्धं दूषितं भवति? दुग्धं सर्वाधिकं नाशवद्वस्तु अस्ति यत् वयम् अस्माकं शीतलकस्य अन्तः स्थापयामः। ग्रामेषु दूषितं भवति वा? न, त्वं केवलं द्विवारं क्वाथयसि तत् सुष्ठु वर्तिष्यते। अधिकांशं शाकं शीतकात् बहिः 2 वा 3 वा दिवसान् यावत् सम्यक् भवितुम् अर्हति। अस्माभिः केवलं कस्यचित् प्रकारकस्य किञ्चित् आर्द्रवस्त्रेण वेष्टितव्यम्। सूक्ष्मतरङ्गयन्त्रस्य उपयोगः परिहर्तुं शक्यते, तथापि उष्णे सति भोजनं खादितव्यम् इति उच्यते। विम्लानं भोक्तव्यं। भवन्तः जानन्ति भोजनं स्वस्य शीतकस्य अन्तः स्थापयित्वा ततः बहिः निष्कास्य तापयित्वा भवन्तः जानन्ति तस्य ऊर्जा न्यूनीक्रियते। तथा च भारते वयं जैसा अन् वैसा मान् इति वदामः। तथा च यदि भवन्तः अन्नं खादितुम् इच्छन्ति यत् ऊर्जायाम् अधिकं नास्ति तर्हि भवतः स्वशक्तिः अपि अधः भविष्यति, अतः तत् वर्जयितव्यम्। सूक्ष्मतरङ्गयन्त्रस्य उपयोगः परिहर्तव्यः। विद्युद्द्वारा वस्त्राणां इस्त्रीकरणं परिहर्तुं शक्यते। पर्याप्तं तस्य अंगार आधारित इस्त्री उपयोगम् अथवा इस्त्रीकृतस्य वस्त्रस्य उपयोगं त्याज्यं न वा? यदा सर्वे इस्त्रीं विना वस्त्राणि प्रयोक्तुम् आरभन्ते तदा तत् सामान्यं भवति किल? अहं वक्तुं प्रयतमानोऽस्मि यत् अस्माकं दैनन्दिनजीवने बहूनि वस्तूनि त्यक्तुं शक्यन्ते। केवलं तदा एव एतत् भविष्यति यदा भवन्तः अवगताः संवेदनशीलाः च भविष्यन्ति यत् भवतः प्रत्येकस्य कार्यस्य प्रतिक्रिया भविष्यति, तस्य दुष्प्रभावाः भविष्यन्ति, तथा च तस्य दुष्प्रभावस्य भुक्तिम् अस्माकं भविष्यत्सन्ततिः तेषां भविष्यत्सन्ततिः करिष्यन्ति। अतः न सर्वकारस्य कृते न समाजस्य कृते न्यूनातिन्यूनं स्वस्य बालकानां कृते भवद्भिः कर्तव्यम्। यथाशक्ति ऊर्जायाः उपयोगं परिहर्तुं, यद्यपि सा सौरशक्तिः अस्ति। अतः भवद्भिः अनुसरणीयः अंगुष्ठनियमः अस्ति यत् अस्माभिः कियत् त्याज्यः इति एकभाज्य त्रीणि वर्जयन्तु। स्मरणम् अतीव सुलभं, तत् कर्तुं च अतीव सुलभम्। अतीव सरलम् अस्तु। यदि भवान् तत् त्यक्तुं शक्नोति तर्हि अतीव सहजतया भवान् स्वस्य ऊर्जायाः आवश्यकताम् एकभाज्य त्रीणि यावत् वर्जयितुं शक्नोति। तथा च मम विश्वासः अस्ति यत् अस्माकं भविष्यस्य सन्ततीनां हिताय ऊर्जायाः आवश्यकताः परिहर्तुं शक्यन्ते, परिहर्तव्याः च। मया च अनेकानि उदाहरणानि दत्तानि। अन्ये कानि वस्तूनि परिहर्तुं शक्यन्ते? ऊर्जायाः महत्त्वपूर्णः उपयोगः वर्जयितुं शक्यते इति ज्ञात्वा भवतः मनसि किम् आगच्छति? अस्तु, अहं करिष्यामि। अहं तस्य विषये उत्तमम् अनुभवामि वा न वा? किमर्थं त्याज्यम् इति? भवन्तः जानन्ति यत् तत् निरर्थकम् अस्ति। किमर्थं मया एतत् कर्तव्यम्? साधु, मया विषयाः स्थापिताः सन्ति, तथा च भवन्तः किं दृष्टिकोणं स्वीकुर्वन्ति, कानि कार्याणि कुर्वन्ति इति भवतः विकल्पः अस्ति। एतत् व्याख्यानं स्पोकन् ट्युटोरियल् टीम् IIT बाम्बे इत्यनेन अनुवादितं, डब् च कृतम् अस्ति। धन्यवादाः।